श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। द्वितीयाध्यायस्य प्रथमे पादे द्वितीयम् अधिकरणं भावार्थाधिकरणम्। अत्र पूर्वम् अधिकरणम् अधुना पठ्यमानम् अधिकरणं मिलित्वा एकम् अधिकरणम् इत्यपि व्यवहारः दृश्यते। यदि एकम् अधिकरणं तर्हि तत्र वर्णकद्वयं वर्तते इति चिन्तनीयम्। क्वचित् पुस्तके भिन्नं भिन्नम् अधिकरणम् इति दृश्यते, अतः तथापि व्यवहारः अस्ति इति स्मर्तव्यम्। पूर्वस्मिन् अधिकरणे विधिवाक्ये विद्यमानानि सर्वाणि पदानि अपूर्वप्रतिपादकानि वा उत एकं किञ्चित् पदं वा इति चिन्तितम्। तत्र पदानाम् अपूर्वप्रतिपादकत्वं कथम् इति चेत् वाक्ये विद्यमानेषु बहुषु पदेषु प्रत्येकं पदम् अपूर्वजनकपदार्थबोधकं चेत् तदानीं सर्वाणि पदानि अपूर्वप्रतिपादकानि भवन्ति। यदि तथा नास्ति, विद्यमानेषु पदेषु एकं किञ्चित् पदम् अपूर्वजनकपदार्थबोधकम्, अपूर्वजनकः यः पदार्थः यागादिः तस्य बोधकं चेत् तर्हि तदेव पदम् अपूर्वप्रतिपादकम् इति ज्ञातव्यं वर्तते। तथा च पूर्वस्मिन् अधिकरणे किम् उक्तम्? सर्वेषां पदानाम् अपूर्वप्रतिपादकत्वं नास्ति, किन्तु वाक्ये विद्यमानस्य एकस्यैव पदस्य इति उक्तम्। तावता तत् एकं पदं किम् इति न निरूपितम्, तत् अस्मिन् अधिकरणे निरूप्यते। विद्यमानेषु पदेषु किं पदम् अपूर्वप्रतिपादकं वर्तते इति निरूप्यते अस्मिन् अधिकरणे। अन्ततो गत्वा सिद्धान्ते धात्वर्थः यागः एव प्रकृतस्थले अपूर्वजनकः इति निरूप्यते। तथा च धातुः यः अस्ति पदं तदेव पदम् अपूर्वजनक अर्थबोधकम्। अपूर्वजनकः यः अर्थः यागः होमः वा तस्य बोधकं भवति इति अन्ते निरूप्यते इति अस्तु। अत्र श्लोकाः एवं वर्तन्ते। द्रव्यादिशब्दतो पूर्वधीर्भावार्थपदादुत द्रव्यादीनां फलार्थत्वात् तच्छब्देन ह्यपूर्वधीः क्रियाद्वारमृते द्रव्यं फलेन न हि युज्यते भावनावाचिनो पूर्वमाख्यातादवगम्यते धात्वर्थव्यतिरेकेण भावना नेति चेन्न तत् सर्वधात्वर्थसम्बद्धः करोत्यर्थो हि भावना धात्वर्थः करणं तस्यां समानपदवर्णितः द्रव्याद्युपकृतिर्दृष्टा धात्वर्थोत्पादनात्मिका इति चत्वारः श्लोकाः पठिताः वर्तन्ते। तेषाम् अर्थः इदम् आम्नायते सोमेन यजेत हिरण्यम् आत्रेयाय ददाति तस्मात् सुवर्णं हिरण्यं धार्यं श्येनेन अभिचरन् यजेत चित्रया यजेत पशुकामः इत्यादि एतानि वाक्यानि वर्तन्ते। तत्र सोम हिरण्य शब्दौ द्रव्यवाचिनौ, सोम शब्दः लतावाची, हिरण्य शब्दः सुवर्ण अथवा रजतवाची, तथा च द्रव्यवाची वाचिनौ एतौ शब्दौ। सुवर्ण शब्दः गुणवाची, श्येन चित्रा शब्दौ कर्मवाचिनौ,
तथा च एतेषु बहुषु वाक्येषु पश्यन्तु द्रव्यवाचिनः शब्दाः केचन कर्मवाचिनः गुणवाचिनः इति विभिन्नाः शब्दाः श्रूयन्ते तैः एतैः द्रव्यादिशब्दैः अपूर्वं प्रत्येति इति पूर्वपक्षी कथयति अर्थात् एतेषु शब्देषु द्रव्यवाचिनः ये वर्तन्ते शब्दाः तैः अपूर्वं ज्ञायते बोध्यते कुतः एवम् उच्यते पूर्वपक्षिणा सः वदति कुतः इत्युक्ते द्रव्यादीनां सिद्धरूपाणां साध्यं फलं प्रति साधनत्वसम्भवात् लोके सिद्धपदार्थस्यैव साधनत्वम् अवगम्यते न तु साध्यपदार्थस्य एतावता यः पदार्थः न क्लुप्तः अर्थात् न सिद्धः किन्तु साध्यः चेत् सः पदार्थः किञ्चित् कार्यं प्रति कारणं साधनं न भवितुमर्हति इति लोके अस्माभिः बहुधा दृष्टं वर्तते तेन किम् अवगम्यते सिद्धः यः पदार्थः स एव साधनं भवितुमर्हति इति अवगम्यते तर्हि पश्यन्तु अत्र वाक्ये यागः अपि श्रुतः द्रव्यादीनि अपि श्रुतानि तेषु पदार्थेषु सिद्धं किम् अस्ति इत्युक्ते द्रव्यमेव न यागः कुतः यागः इतः परं साध्यः द्रव्यादीनि उपयुज्य यागः कर्तव्यः वर्तते साध्यः सः वर्तते तथा च साध्यरूपस्य तस्य यागस्य किञ्चित् कार्यं प्रति साधनत्वेन विधानं न युज्यते लोके तथैव अस्माभिः अनुभूयते सिद्धस्यैव विधानं साधनत्वेन इति अतः सिद्धं यद्द्रव्यं तदेव अत्र फलोद्देशेन विधीयते साधनत्वेन तथा च फलजनकं यत् तदेव मध्ये व्यापाररूपेण स्थितस्य अपूर्वस्यापि जनकं भवति फलं प्रति द्रव्यमेव साधनं चेत् अस्माभिः अपूर्वं किमर्थं कल्प्यते इत्युक्ते फलं तु कालान्तरे उत्पत्स्यते द्रव्यं वा यागः वा अधुनैव नश्यति अतः मध्ये कश्चन व्यापारः अपेक्षितः इति कृत्वा अपूर्वम् अस्माभिः कल्पितं चेत् फलजनकं यद् भवति तदेव अपूर्वस्यापि जनकं भवति व्यापारस्यापि तदेव जनकं भवति तस्मात् द्रव्यं फलसाधनं चेत् अवश्यम् अपूर्वं प्रत्यपि इदमेव द्रव्यं साधनं भवति इति निश्चितुं शक्यते तस्मात् द्रव्यबोधकः शब्दः यः वर्तते स एव शब्दः अपूर्वप्रतिपादकः अपि इति पूर्वपक्षिणा उच्यते पंक्तिम् अहं पठामि द्रव्यादीनां सिद्धरूपाणां साध्यं फलं प्रति साधनत्वसम्भवात् कुतः यागस्य धात्वर्थस्य क्रियारूपस्य फलसाधनत्वं न संभवति इति प्रश्नः उदेति किल स्वयं पूर्वपक्षी उत्तरं वदति यागदानादिरूपस्तु भावार्थः स्वयमपि फलवत् साध्यत्वात् न साधनं भवितुमर्हति अधुनैव अस्माभिः चिन्तितं लोके सिद्धस्यैव पदार्थस्य साधनत्वेन विधानं युज्यते इति धात्वर्थस्तु न सिद्धपदार्थः किन्तु साध्यपदार्थः किमिव फलमिव अत एव धात्वर्थस्य फलसाधनत्वं न वक्तुं शक्यते इति पूर्वपक्षी कथयति पश्यन्तु यागदानादिरूपस्तु भावार्थः धात्वर्थः स्वयमपि फलवत्
फले फलमिव फलं यथा साध्यरूपं वर्तते तद्वत् साध्यरूपत्वात् न साधनं भवितुमर्हति। ततः तस्मात् द्रव्यादीनां फलं प्रति करणत्वात् साधनत्वात् द्रव्यादि शब्दाः अपूर्व प्रत्यायकाः। द्रव्यादि शब्दाः एव अपूर्व प्रत्यायकाः। तथा च पश्यन्तु पूर्वस्मिन् अधिकरणे किं निरूपितम्? एकमेव पदम् अपूर्व प्रत्यायकम् इति निरूपितम्। तत्पदं किमिति अत्र विचार्य पूर्वपक्षिणा किं निरूपितम्? अधुना वाक्येषु विद्यमानानि बहूनि पदानि न अपूर्व प्रत्यायकानि किन्तु एकमेव तदपि पदं द्रव्यबोधकं यत् पदं तदेव इति पूर्वपक्षिणा एतावता साधितं वर्तते। तथा च किं जातं? द्रव्यादीनां फलं प्रति करणत्वात् द्रव्यादि शब्दाः अपूर्व प्रत्यायकाः इति प्राप्ते। एतावत् पर्यन्तं पूर्वपक्षः। इतः परं सिद्धान्तः उच्यते क्रियां विना द्रव्याणि फलं साधयितुं न क्षमन्ते। कथं? पचिक्रियामन्तरेण काष्ठस्थाल्यादीनाम् ओदन साधकत्व अदर्शनात्। पूर्वपक्षिणा किम् उक्तं? लोके दृश्यमानः न्यायः कश्चन प्रदर्शितः, तेन किं साधितं पूर्वपक्षिणा इत्युक्ते सिद्धस्यैव पदार्थस्य साधनत्वेन विधानम् इति कथितं, परन्तु तत् सम्यक् नास्ति इति निरूप्यते सिद्धान्तिना। कथम् इति पश्यन्तु। द्रव्याणि सिद्धान्येव अथापि फलं साधयितुं न क्षमन्ते। कदा? काञ्चित् क्रियां न आश्रयं प्राप्नुवन्ति चेत् एतानि द्रव्याणि तदानि एतानि न साधनानि भवितुमर्हन्ति। तत्र लौकिकः दृष्टान्तः प्रदर्श्यते। पचिक्रियाम् अन्तरेण पाकरूपक्रिया या अस्ति तया सह अनन्वितं द्रव्यम् असम्बद्धं द्रव्यं न ओदनं जनयति। पश्यन्तु, काष्ठः अत्र वर्तते, पाकस्तु अन्यत्र प्रचलति। स्थाली अत्र वर्तते, पाकस्तु अन्यत्र वर्तते चिन्तयतु। तर्हि अत्र विद्यमाना स्थाली वा काष्ठः वा न ओदनं प्रति साधनं भवितुमर्हति। तर्हि कीदृशः काष्ठः, कीदृशी वा स्थाली ओदनं प्रति साधनं भवितुमर्हति इति चेत् पाकक्रियायां समाविष्टं द्रव्यं सम्बद्धं द्रव्यं काष्ठः वा भवतु स्थाली वा भवतु तदेव साधनं भवितुमर्हति इति अस्माभिः लोके दृश्यते एव। तदेव सिद्धान्ती कथयति पचिक्रियामन्तरेण काष्ठस्थाल्यादीनाम् ओदन साधकत्व अदर्शनात्। अतः भावनावाचिना यजति ददाति इत्याख्यातेन अपूर्वं प्रतीयते। अनेन किम् अवगतम् इत्युक्ते द्रव्यवाचिना शब्देन अपूर्वं प्रतीयते इति यदुक्तं तत् न समीचीनं, किन्तु क्रियाप्रतिपादकेन क्रियावाचकेन क्रियाबोधकेन शब्देन एव अपूर्वं प्रतीयते इति सिद्धान्तिना उक्तम्। इतः परम् अत्र विचारः अस्मिन्नेव विषये धात्वर्थः भावना इति पदार्थद्वयं वर्तते वा, अर्थात् धात्वर्थः इत्यनेन व्यापारः शरीरनिष्ठा चेष्टा, तदतिरिक्ता आत्मनिष्ठा भावना कृतिः वर्तते न वा इत्यादि विचारः आरभ्यते। अत्र धात्वर्थः एव भावना तदन्या वा। किमर्थम् अयं विचारः आरब्धः इति चेत् पश्यन्तु, ददाति यजते इत्यादि शब्दैः यः अर्थः प्रतिपाद्यते स एव अर्थः फलं प्रति साधनं भवति, अर्थात् अपूर्वं प्रति जनकं भवति इत्यपि सिद्धान्तिना साधितं। तर्हि यजते
अथवा ददाति इत्यादि शब्दैः कः अर्थः बोध्यते? केवलं शरीरनिष्ठः व्यापारविशेषः तद्बोध्यते वा, अथवा आत्मनिष्ठः यः व्यापारः भावनाशब्देन आर्थिभावनाशब्देन उच्यते तदपि मिलित्वा धातुना एव बोध्यते वा? अयं व्यापारः आत्मनिष्ठः व्यापारः धात्वर्थापेक्षया अतिरिक्तः न वा इत्यादि संशयाः वर्तन्ते। तेषां संशयानां दूरीकरणार्थम् अयं ग्रन्थः अग्रे प्रवर्तते। आदावेव प्रश्नः, धात्वर्थः एव भावना तदन्या वा तदतिरिक्ता वा? अर्थात् पचति इत्यत्र पश्यामः, अधिश्रयणादि अधश्रयण पर्यन्तं कश्चन व्यापार कलापः भवति, समूहः। अधिश्रयणम् इत्युक्ते ज्ञायते किल, पात्रं जलपूरितं पाकार्थम् अग्नेः उपरि स्थाप्यते, तदेव अधिश्रयणं। ततः परं काष्ठे ज्वालनं काष्ठानां ज्वालनम् इत्येवं रूपेण फूत्कारः इत्येवं बहवः व्यवहाराः भवन्ति। तेषां सर्वेषां संग्रहार्थं कथं व्यवहारः क्रियते? अधिश्रयणादि अधश्रयण पर्यन्तम्। अधश्रयणं नाम पाकानन्तरं पुनः तत्पात्रम् अधः स्थाप्यते, पाकः समाप्तः इति। तर्हि तन्मध्ये बहवः व्यापाराः भवन्ति। अतः सर्वेषां व्यापाराणां संक्षेपेण कथनार्थम् अधिश्रयणादि अधश्रयण पर्यन्तं व्यापारः इति शास्त्रे व्यवहारः क्रियते। तेषु व्यापारेषु आत्मनिष्ठः यः व्यापारः आर्थीभावना उच्यते सोऽपि अन्तर्भवति वा अथवा न अन्तर्भवति? सः व्यापारः भिन्नः एतदपेक्षया, अर्थात् अधिश्रयणादि अधश्रयण पर्यन्तं ये व्यापाराः उक्ताः तदपेक्षया भिन्नः अयं व्यापारः आत्मनिष्ठः इति संशयः। तदेव अत्र पृच्छते, धात्वर्थः एव भावना तदन्या वा? तत्र प्रथमः पक्षः धात्वर्थः एव इति। तत् खण्ड्यते, न तावद् धात्वर्थः। कुतः? तस्य तां प्रति करणत्वोक्तेः। तस्य तां प्रति अर्थात् तस्य इत्युक्ते धात्वर्थस्य शरीरनिष्ठ व्यापारस्य अधिश्रयणादि अधश्रयण पर्यन्तं कश्चन व्यापार कलापः अस्ति इत्युक्तं किल, सः व्यापार कलापः तां प्रति आर्थीभावनां प्रति करणत्वेन अन्वयः निरूप्यते। अस्माभिः पूर्वेषु ग्रन्थेषु न्यायप्रकाशादिषु अयं विषयः पठितः स्यात्। आर्थीभावनायाः करणाकांक्षायां धात्वर्थस्य करणत्वेन अन्वयः समानपदश्रुतेः इति पठितं स्यात्। तत्र किम् उच्यते? आर्थीभावनायाः करणाकांक्षायां धात्वर्थः अयमेव व्यापारः शरीरनिष्ठः अधुना यः निरूपितः अधिश्रयणादि अधश्रयण पर्यन्तः व्यापारः स एव करणत्वेन अन्वेति इत्युक्तम्। अनेन किम् अवगम्यते? अयं व्यापारः यः कलापः उक्तः शरीरनिष्ठः सः अन्यः, सः करणत्वेन अन्यत्र अन्वेति। अन्यत्र इत्युक्ते आत्मनिष्ठ व्यापारे आर्थीभावनायां करणत्वेन अन्वेति इत्युक्ते आर्थीभावना अन्या, अयं व्यापारकलापः अन्यः इति स्पष्टं ज्ञायते। यदि उभयोः ऐक्यं स्यात् तर्हि कथम् अस्य शरीरनिष्ठ व्यापारस्य करणत्वेन आर्थीभावनायाम् अन्यत्र अन्वयः इति वक्तुं शक्यते? नैव शक्यते। तेन किम् अवगम्यते स्पष्टम्? आर्थीभावना इत्याख्यः यः व्यापारः सः अन्यः आत्मनिष्ठः। अनन्तरं धात्वर्थः यः व्यापारकलापः सः अन्यः।
इति स्पष्टं ज्ञायते इति सिद्धान्तिनः अभिप्रायः वर्तते। तदर्थं सः स्वकीयं मतं निरूपयितुं एनं ग्रन्थं लिखति। तस्य धात्वर्थस्य अर्थात् शरीरनिष्ठ व्यापारस्य तां प्रति आर्थी भावनां प्रति करणत्व उक्तेः अनेन धात्वर्थापेक्षया अयं धात्वर्थः नास्ति। अयं यः आत्मनिष्ठ व्यापारः सः धात्वर्थः नास्ति इति ज्ञातं। ततः परं न द्वितीयः तदन्या वा इत्युक्तं, तदन्या अपि नास्ति इति वदति। धात्वर्थ व्यतिरिक्तायाः क्रियायाः दुर्लक्ष्यत्वात्। अधुना पूर्वपक्षी एव पृच्छति इति मन्तव्यं। पूर्वपक्षी किं कथयति? धात्वर्थापेक्षया अन्यः अयम् आत्मनिष्ठव्यापारः इति चेत् न। कुतः? निरूपयितुमेव न शक्यते। तादृशव्यापारः कश्चन अतिरिक्तः अस्ति इति निरूपयितुमेव न शक्यते इति चेत् न इति सिद्धान्ती कथयिष्यति। कथं निरूपणीयम् इति प्रदर्शयिष्यति। आदौ सिद्धान्तिनः उपरि तत्र प्रतिबन्धः क्रियते। अतिरिक्तः धात्वर्थापेक्षया अतिरिक्तः कश्चन व्यापारः नास्ति इति। कथं पश्यन्तु। न द्वितीयः धात्वर्थव्यतिरिक्तायाः आर्थीभावनायाः क्रियायाः, क्रियाशब्देन अत्र आर्थीभावना उच्यते, धात्वर्थव्यतिरिक्तायाः क्रियायाः दुर्लक्ष्यत्वात् इति चेत् एतावत्पर्यन्तं प्रश्नः उत्तरं दीयते। मैवं निरूपयितुं शक्यते। कथं? सर्वधात्वर्थसम्बद्धस्य करोति रूपस्य लक्षयितुं शक्यत्वात्। पठति इति पदं स्वीकुर्मः। अस्य विवरणं कर्तव्यं चेत् किं वदामः? पठनं करोति इति विभजामः, विभागं कुर्मः। तदानीं पश्यन्तु, पठति इत्यत्र पठ धातुः वर्तते, तस्य विवरणार्थं पठनम् इति शब्दः प्रयुज्यते। अनन्तरं ति इति यः प्रत्ययः वर्तते, तिप् प्रत्ययः, आख्यातप्रत्ययः, तस्य विवरणार्थम् अस्माभिः करोति इति शब्दप्रयोगः क्रियते। पठति इत्यस्य विवरणं कथं क्रियते? पठनं करोति इति विवरणं क्रियते। तत्र करोति न यत्नस्य विवरणं क्रियते। यदि धात्वर्थापेक्षया यत्नः न अतिरिक्तः व्यापारः, तर्हि अत्र पठ धात्वर्थ विवरण वेलायामेव सोऽपि अन्तर्भवेत्। पठनम् इत्यनेनैव तस्यापि अन्तर्भावः भवेत् इति कृत्वा पृथक्तया विवरणार्थं करोति शब्दस्य प्रयोजनमेव, करोति शब्दस्य प्रयोगः एव न भवति, परन्तु क्रियते लोके। तेन किम् अवगम्यते? करोतिना विव्रियमानस्य व्यापारस्य धात्वर्थापेक्षया पृथक् विद्यमानत्वात् धात्वर्थापेक्षया अयम् आत्मनिष्ठव्यापारः आर्थीभावनाख्यः लोके प्रसिद्धः एव इति ज्ञायते। तदर्थम् अत्र पंक्तिः एवं उल्लिखिता। सर्वधात्वर्थसम्बद्धस्य करोति रूपस्य लक्षयितुं शक्यत्वात्। तदुक्तम् आचार्यैः तंत्रवार्तिके। धात्वर्थ व्यतिरेकेण यद्यपि एषा न लक्ष्यते तथापि सर्वसामान्य रूपेणैवावगम्यते। धात्वर्थ व्यतिरेकेण यद्यपि एषा न लक्ष्यते, कुत्र? पठति इत्यादिषु भवता न अंगीक्रियते पूर्वपक्षिणा, तथापि सर्वसामान्य रूपेणैव अवगम्यते। सर्वत्र पठति, यजते, एवं रूपेण गच्छति इत्यादिषु बहुषु सर्वेषु स्थलेषु धात्वर्थापेक्षया अतिरिक्तः कश्चन व्यापारः तत्र अवगम्यते एव। तदेव अत्र उक्तं। तथापि सर्वसामान्य रूपेण अर्थात् सर्वधात्वर्थ अनुकूलत्वेन इत्यभिप्रायः। पश्यन्तु, पठति इत्यत्र पठनं धात्वर्थः। यथा वा पचति इत्यत्र अधिश्रयणादि अधश्रयण पर्यन्तं कश्चन
व्यापारकलापः वर्तते तद्वत् पठति इत्यत्र पठ् धातोः यः अर्थः व्यापारकलापः तत्रापि पुस्तक उन्नयनादि मुख उद्घाटनं पठनम् इत्येवं रूपेण तत्र बहवः व्यापाराः भवेयुः तत्सर्वं तत्र अन्तर्भवन्ति तादृश व्यापारजनकत्वेन आर्थीभावना आत्मनिष्ठ व्यापारः प्रसिद्धः भवति केवलं पठति इत्यत्र मात्रं न गच्छति एवं पश्यति यत्र क्वापि स्वीकुर्वन्तु सर्वत्र तत्तद्धात्वर्थः यः व्यापारकलापः तदनुकूलतया कश्चन व्यापारः आत्मनिष्ठः कृतिरूपः आर्थीभावनाख्यः सिद्ध्यत्येव तदेव मनसि निधाय आचार्येण किम् उक्तं सर्वसामान्यरूपेणैव अवगम्यते सर्वसामान्यं नाम सर्वत्र अनुकूलत्वेन धात्वर्थानुकूलत्वेन सर्वत्र अवगम्यते एव इत्यर्थः अन्यैरपि उक्तं किम् उक्तं सिद्धसाध्य स्वभावाभ्यां धात्वर्थो द्विविधस्तयोः अन्योत्पादनानुकूलात्मा भावना साध्य रूपिणी अत्र सिद्ध साध्य पदयोः प्रयोगः कृतः वर्तते परन्तु कस्मिन् अर्थे प्रयोगः कृतः इति सम्यक् स्पष्टं ज्ञातव्यं वर्तते कुतः अव्यवहित प्राक् सिद्धपदस्य साध्यपदस्य च प्रयोगः कृतः कथं द्रव्यं लोके सिद्धपदार्थः तस्यैव साधनत्वेन विधीयते इति तत्र सिद्धत्वम् अन्यादृशम् अत्र निरूप्यमानम् अन्यादृशम् अत्र कीदृशं सिद्धत्वम् इत्युक्ते नामपदेन बोध्यमानत्वं सिद्धत्वम् नाम शब्दः ज्ञायते किल सुबन्त शब्दः तेन निर्दिश्यते चेत् तेन यः पदार्थः निर्दिश्यते सः पदार्थः सिद्धपदार्थः इत्युच्यते इदं स्पष्टं ज्ञातव्यं न भ्रमितव्यं पूर्वं यद् निरूपितं तदपेक्षया अत्र वैलक्षण्यं वर्तते पश्यन्तु अहम् उदाहरणार्थम् एवं वदामि सोमः इति मया उक्तम् अधुना अयं यः शब्दः वर्तते सः शब्दः सिद्धपदार्थं बोधयति वा साध्यपदार्थं बोधयति वा सिद्धपदार्थं बोधयति अत्र तु क्लेशो नास्ति उभयथापि सोमः सिद्धपदार्थः एव अहम् अन्यत् स्पष्टम् उदाहरणं किञ्चित् वदामि पठति इति वर्तते किल पठति अस्य विवरणवेलायां मया पठ धातोः विवरणार्थम् एकः शब्दः उपयुज्यते कः शब्दः पठनम् इति अधुना धात्वर्थः एव मया विव्रियते न तु अन्यः क्रिया एव विव्रियते परन्तु अधुना अयं शब्दः पठनम् इति शब्दः सिद्धपदार्थं सिद्धम् अर्थं बोधयति वा अथवा साध्यम् अर्थं बोधयति वा साध्यमर्थं बोधयति साध्यमर्थं बोधयति नास्ति सिद्धम् अर्थं बोधयति इति वक्तव्यं कुतः पश्यन्तु पठनम् इति शब्दः नामशब्दः वा तिङन्तः वा क्रियापदं वा नामशब्दः तर्हि नामशब्देन यः अर्थः उच्यते सः सिद्धपदार्थः इति अत्र अस्मिन् श्लोके स्वीकर्तव्यम् अत्र तादृशव्यवहारः अत एव विशिष्य उच्यते तर्हि पश्यन्तु धात्वर्थः द्विविधः सिद्धसाध्यभेदेन तत्र पठति इत्यस्य विवरणवेलायाम् अस्माभिः नामशब्देन कस्य विवरणं क्रियते पठति इति शब्दः वर्तते प्रश्नमेकवारं पुनः वदामि पठति इति शब्दस्य विवरणं यदा क्रियते तदानीम् एकेन नामशब्देन कस्यचित् विवरणं क्रियते अन्येन नामशब्दभिन्नेन अर्थात् आख्यातान्तेन शब्देन
विवरणं कस्यचित् क्रियते तत् कथं कस्य विवरणं क्रियते इति वक्तुं शक्यते वा केन शब्देन कस्य विवरणं क्रियते इति धातोः धात्वर्थस्य विवरणं क्रियते केन क्रियते नामशब्देन वा आख्या तिङन्तेन वा तिङन्तेन नास्ति पठनम् इति धातुर्थस्य पठनम् इति नामशब्देन धात्वर्थस्य विवरणं क्रियते तर्हि धात्वर्थः कीदृशः सिद्धपदार्थः वा साध्यपदार्थः वा सिद्धपदार्थः अत्र तु पारिभाषिकम् इदं वर्तते सर्वम् अत एव विशिष्य किञ्चित् निरूपणीयं तत्र वार्तिकेऽपि कश्चन श्लोकः वर्तते साध्यात्मकोऽपि धात्वर्थः यदा नाम्ना अभिधीयते तदा द्रव्यवदेव असौ निष्पन्नात्मा प्रतीयते इति कश्चन वार्तिकश्लोकः वर्तते पश्यन्तु पूर्वम् अस्माभिः सिद्ध साध्य इति व्यवहारः कृतः कुत्र कृतः द्रव्य विषये द्रव्यं सिद्धपदार्थः यागस्तु साध्यपदार्थः इति पूर्वपक्षिणा उक्तं सम्यक् अस्ति वा यदि तया दृष्ट्या दृश्यते तर्हि प्रकृतस्थले पठति इत्यत्र पठ धात्वर्थः यः अस्ति सः वस्तुगत्या वास्तविक रीत्या अर्थात वस्तु स्वभावेन चिन्तयामः चेत् पठ धात्वर्थः यः अस्ति सः सिद्धपदार्थः वा साध्यपदार्थः वा अधुना यः नियमः उक्तः नामशब्दः आख्यातशब्दः इति तत्सर्वं विस्मृत्य किञ्चित् चिन्त्यताम् वास्तविकं स्वरूपं अवबोध्य किञ्चित् चिन्त्यते चेत् पठति इत्यत्र पठ धात्वर्थः यः अस्ति सः सिद्धपदार्थः वा साध्यपदार्थः वा सिद्धपदार्थः पश्यन्तु मया प्रश्नः सम्यक् कदा क्रियते इति पृच्छन् चिन्तिताम् इत्युक्ते पठति इत्यत्र पूर्वम् अस्माभिः पूर्वपक्षवेलायां यदुक्तं सिद्धपदार्थः साध्यपदार्थः इति तदादाय चिन्त्यते अर्थात् वस्तु सामर्थ्यम् आदाय चिन्त्यते कीदृश शब्देन निरूप्यते इत्यादिकं न आलोच्यते अधुना केवलं भवताम् अवगमनार्थं मया एवं पृच्छते पठति इत्यत्र धात्वर्थः यः व्यापारः सः सिद्धपदार्थः वा साध्यपदार्थः वा वस्तुमर्यादाम् आदाय साध्यपदार्थः परन्तु सोऽपि साध्यपदार्थः अधुना सिद्धपदार्थः इत्युच्यते किम् आधारीकृत्य नामपदम् इति कृत्वा नामपदेन प्रतिपाद्यते इति कृत्वा सम्यक् गृहीतं वा अधुना गृहीतम् इदमेव वार्तिकेन उच्यते पश्यन्तु साध्यात्मकोऽपि धात्वर्थः वस्तुगत्या साध्यात्मकः वस्तुगत्या इत्युक्ते वस्तुस्वरूपेण तस्य वस्तुनः इदमेव सामर्थ्यं वर्तते साध्यात्मकत्वमेव तस्य सामर्थ्यम् अथापि यदा नाम्ना अभिधीयते नामशब्देन सः पदार्थः बोध्यते तदा द्रव्यवदेव सोमादिद्रव्यवदेव असौ धात्वर्थः निष्पन्नात्मा सिद्धत्वेन प्रतीयते अतएव पश्यन्तु पठति इत्यस्य विवरणवेलायां पठनम् इति नामशब्देन धात्वर्थः व्यापारः क्रिया शरीरनिष्ठा चेष्टा बोधिता इति कृत्वा सः पदार्थः कीदृशः सम्पन्नः अधुना सिद्धपदार्थः सम्पन्नः कुतः नामशब्देन प्रतिपादितत्वात् तदेव अत्र श्लोके उच्यते सिद्ध साध्य स्वभावाभ्यां धात्वर्थः द्विविधा द्विविधा वर्तते तयोः अर्थयोः द्विविध अर्थयोर्मध्ये
अन्य उत्पाद अनुकूलात्मा भावना धात्वर्थानुकूला भावना साध्य रूपिणी तर्हि धात्वर्थः नाम शब्देन प्रतिपादितः धात्वर्थः कीदृश रूपः भवति भावना साध्य रूपिणी चेत् धात्वर्थः द्विविधः इत्युक्तः तयोः भावना आख्यातेन करोति न विव्रियमाणा आर्थी भावना साध्य रूपिणी चेत् अन्यः पदार्थः धात्वर्थः कीदृशः भवेत् साध्यरूपः भवेत् क्षम्यतां सिद्धरूपः सम्यक् भवता सम्यक् उक्तं सिद्धरूपः भवेत् श्लोकस्य अर्थः सम्यक् गृहीतः वा अधुना गृहीतम् गृहीतम् तस्य विवरणम् अग्रे क्रियते पचति इत्युक्ते पाकं करोति इत्येतम् अर्थं सर्वे जनाः प्रतीयन्ति जानन्ति इत्यर्थः तत्र पाकः पक्तिः पचनम् इत्येतैः नामशब्दैः शब्दैः इति वर्तते नामशब्दैः इति अस्माभिः स्वीकर्तव्यम् नामशब्दैः व्यवह्रियमाणः लिङ्गकारक संख्यायोग्यः पश्यन्तु अत्र पचति इति पदस्य विवरणवेलायां पच धात्वर्थस्य विवरणं पाकः पचनं पक्तिः इति क्रमेण सुबन्तशब्देन नामशब्देन क्रियते पाकः इत्यत्र घञ् प्रत्ययः पक्तिः इत्यत्र तिन् पचनम् इत्यत्र ल्युट् एतैः शब्दैः पच धात्वर्थः निरूप्यते तत्र निरूप्यते इत्येतावन्मात्रं न तत्र लिङ्गस्य व्यवस्था वर्तते पचनम् इत्यत्र नपुंसकत्वं प्रतीयते पक्तिः इत्यत्र स्त्रीलिङ्गत्वं पाकः इत्यत्र पुंस्त्वम् इति लिङ्गस्य व्यवहारः तत्र दृश्यते लिङ्ग अन्वयी वर्तते इत्यर्थः एवं संख्यापि पाकाः पाकः इति वचन व्यत्यासः अपि तत्र शक्यः निरूपयितुं तेन किम् अवगम्यते वचनान्वयी अपि वर्तते तथा च धात्वर्थः अधुना लिङ्ग संख्यादि अन्वयी जातः तदेव अत्र उक्तं लिङ्गकारक संख्या योग्यः धात्वर्थः कारकं कथम् इत्युक्ते पश्यन्तु सः पाकेन श्रेष्ठः वर्तते इति उच्यते चेत् तत्र साधनत्वं तृतीयया अवगम्यते पाकं करोति अत्र पाकशब्दोत्तरं कर्मत्वं ज्ञायते द्वितीयया तर्हि कारकमपि तत्र अन्वितं वर्तते इति ज्ञायते तथा च लिङ्गकारक संख्या योग्यः भवति धात्वर्थः सिद्धस्वभावः सः करोति इत्यनेन व्यवह्रियमाणः लिङ्गाद्यपेतः तत्र लिङ्गान्वयः न भवति संख्यान्वयः भवति कदाचित् करोति इति कस्य विवरणं क्रियते आत्मनिष्ठ व्यापारस्य यत्नस्य आख्यातार्थ भावनायाः तत्र करोति इत्यत्र लिङ्गस्य अन्वयः नास्ति एवं कारकस्य च अन्वयः नास्ति अत एव करोति इत्यनेन व्यवह्रियमाणः लिङ्गाद्यपेतः साध्यस्वभावः तत्र सिद्धस्वभावद्योतनाय यथा घञ् प्रत्ययादयः विहिताः पाकः इत्यत्र घञ् प्रत्ययः पक्तिः इत्यत्र क्थिन् इत्येवं रूपेण तथा साध्यस्वभावद्योतनाय आख्यात प्रत्यय विधिः कृतः वर्तते सम्यक् पंक्त्यर्थः गृहीतः वा गृहीतः तच आख्यात प्रत्ययार्थः ओदन उत्पत्तेः अनुकूलः पचति इत्यत्र पाकानुकूलः भवति आख्यातार्थः आर्थी भावना पठति इत्यत्र पठनानुकूलः भवति पश्यति इत्यत्र दर्शनानुकूलः व्यापारः तत्र धात्वर्थानुरोधेन अनुकूल व्यापारः अपि भिद्यते एतावत् पर्यन्तं सम्यक् गृहीतं वा इतः परं पश्यन्तु
अन्यः कश्चन विचारः अत्रैव किञ्चित् सावधानतया द्रष्टव्यं वर्तते। ततो ततः भवितुः ओदनस्य प्रयोजकव्यापारत्वात् निजन्तेन भावनाशब्देन उच्यते इति अन्ये भावनापक्षाः अयुक्ताः। ततः तस्मात् कारणात् भवितुः ओदनस्य प्रयोजकव्यापारत्वात् अधुना अनेन वाक्येन शाब्दी भावनायाः विवरणं क्रियते। कथम् इति पश्यन्तु। भवितुः ओदनस्य साक्षात् जनकः भवति आत्मनिष्ठ व्यापारः अर्थात् आर्थी भावना। अयं विषयः सम्यक् गृहीतः वा? परंपरया प्रयोजिका भवति शाब्दी भावना। पश्यन्तु, आचार्यः शिष्यं प्रेरयति जलमानय इति। जलानयनं प्रति शिष्य आत्मनिष्ठः व्यापारः साक्षात् जनकः भवति, व्यापारजनकः भवति। तद्वत् परंपरया जलानयन रूप क्रियां प्रति आचार्य आत्मनिष्ठः अभिप्राय विशेषः शाब्दी भावना अपि कारणं भवति। अतएव परंपरया प्रयोजकम् इत्युच्यते। सम्यक् अस्ति वा? साक्षात् कारणं चेत् कारणमित्येव व्यवह्रियते, परंपरया कारणं चेत् प्रयोजकम् इत्युच्यते। व्यवहारः कथं क्रियते इति गृहीतः वा? साक्षात् कारणं चेत् सः जनकः, परंपरया चेत् प्रयोजकः। अत्र आर्थी भावना साक्षात् जनिका वर्तते, धात्वर्थ व्यापार जनिका वर्तते। परंपरया जनिका अस्ति शाब्दी भावना। अतएव शाब्दी भावना प्रयोजकम् इत्युच्यते, प्रयोजिका इति उच्यते। अयं विषयः सम्यक् गृहीतः वा? गृहीतः। भवितुः ओदनस्य प्रयोजक व्यापारत्वात् निजन्तेन भावना शब्देन उच्यते। भावयति यथा भवेत् तथा करोति इत्यर्थः। अत्र भावयति इति शब्देन आर्थी भावना अपि वक्तुं शक्या, शाब्दी भावना अपि वक्तुं शक्या। उभयोः अपि व्यवहारः भावयति इति शब्देन कर्तुं शक्यते। यथा भवेत् तथा करोति इत्यर्थः। अतः भावयति इति व्यवहारः, इति शब्देन व्यवहारः क्रियते। पश्यन्तु, एतद् अतिरिक्त भावनापक्षाः केचन उक्ताः बहुषु ग्रन्थेषु, ते सर्वेपि अयुक्ताः इति खण्ड्यते। ते पक्षाः के वर्तन्ते खण्डिताः? तत्र किञ्चिदिव अत्र निरूप्यते। प्रयत्नः भावना इति चेत् प्रयत्नः एव आर्थी भावना इति कश्चन पक्षः वर्तते। स चायं पक्षः अस्माभिरपि गृहीतः एव, परन्तु क्वचित् क्लेशः वर्तते। अत्र अग्रिमपङ्क्तेः पठनात् प्राक् अस्माभिः इदमपि किञ्चित् बुद्धौ स्थापनीयम्। अत्र भावयति इति शब्देन कस्य व्यवहारः कृतः, कः पदार्थः बोधितः, आर्थी भावना वा शाब्दी भावना वा इति चेत् उभयमपि इति गृहीतं वा? भावयति इत्यनेन उभयमपि वक्तुं शक्यते, आर्थी भावना शाब्दी भावना च। भावयति इति शब्दस्य कः अर्थः? यथा भवेत् तथा करोति इत्यर्थः। सम्यक् अर्थः गृहीतः वा? अहं किञ्चित् स्मारयामि। अस्माभिः अर्थसंग्रहः पठितः, तदानीं लक्षणं किम् उक्तं? भवितुर्भवनानुकूलः भावकव्यापारविशेषः इति कस्य लक्षणम् उक्तं? भावनायाः लक्षणं। कस्याः भावनायाः?
ते सामान्यम् उभयोः अपि भावनयोः लक्षणमिदं सामान्यतया उक्तं। तस्य संग्रहः एव भावयति इति शब्देन क्रियते। तर्हि अत्र भावयति इत्यनेन उभयोः लक्षणम् उक्तम् इत्येव स्वीकर्तव्यम्। इदं किमर्थम् उच्यते? अग्रे अन्ये भावनापक्षाः अयुक्ताः इति उक्तं किल? इति उक्त्वा झटिति किम् आरब्धं? प्रयत्नः भावना इत्यस्तु इत्यारभ्यते। तत् सम्यगेव किल अस्ति? अस्माभिरपि तथैव किल अङ्गीक्रियते? प्रयत्नः एव आर्थी भावना इति अङ्गीक्रियते। सम्यक् उच्यताम्। प्रयत्नः इति आर्थिक भावना तथैव किल अङ्गीक्रियते, सम्यगेव अस्ति। किमर्थम् एते पक्षाः अयुक्ताः इत्यारभ्य प्रप्रथमं प्रयत्नः खण्ड्यते इति किमर्थं वक्तव्यम् इति चेत् पश्यन्तु, उभयसामान्यं न भवति इदं। प्रयत्नः यद्यपि आर्थी भावना इति अङ्गीकर्तुं शक्या, अथापि शाब्दी भावना नाम प्रयत्नः इति वक्तुं शक्यते वा? न शक्यते। अतएव भावयति इत्यनेन उभयोः संग्रहः भवति। यत्नः इत्यनेन वा स्पन्दः इत्यनेन वा अथवा अन्यः विच्छेदः इति अग्रे निरूप्यते सः पदार्थः वा न उभयं भवितुमर्हति। शाब्दी भावना आर्थी भावना उभयं भवितुं नार्हति। अतएव सः पक्षः खण्डितः इति उच्यते। पश्यन्तु, प्रयत्नः भावना इति चेत् न, कुतः न इत्युच्यते? तत्र आर्थी भावना प्रयत्नः इत्युक्तं चेदपि स्वीकर्तुं शक्यते, परन्तु क्वचित् क्लेशः भवति। कुत्र क्लेशः भवति? रथो गच्छति इत्यत्र क्लेशः भवति। कुतः? प्रयत्नः इत्युक्ते आत्मनिष्ठव्यापारः इत्युक्तम्। आत्मनिष्ठव्यापारः इत्युक्तं चेदेव किम् अवगम्यते? अयं यत्नः चेतनपदार्थवृत्तिधर्मः, चेतनधर्मः इति ज्ञायते, न तु अचेतनधर्मः। आत्मनिष्ठव्यापारः इत्युक्तत्वादेव चेतनवृत्तिधर्मः इति ज्ञायते। तर्हि आर्थी भावना इत्युक्ते प्रयत्नः आत्मनिष्ठव्यापारः चेत् रथो गच्छति इत्यत्र रथे गमनानुकूलायाः कृतेः अप्रसिद्धत्वात्। कुतः अप्रसिद्धिः? रथः न चेतनपदार्थः। कथं रथे अचेतने आत्मनिष्ठव्यापारः भवेत्? नैव भवति। अतः प्रयत्नः एव आर्थी भावना चेत् किं न संगच्छते? रथो गच्छति इत्यत्र आत्मनिष्ठव्यापारस्य अप्रसिद्धत्वात् रथे न संगच्छते। तर्हि भावयति इत्युक्तं चेत् संगच्छते वा? अवश्यं संगच्छते। कथं? भावयति इत्यस्य अर्थः कः? यथा भवेत् तथा करोति इत्येव अर्थः। सः यः कोऽपि भवतु, प्रयत्नः वा भवतु, अन्यः वा कश्चन व्यापारः भवतु, सम्यक् संगच्छते। रथो गच्छति इत्यत्र गमनानुकूला कृतिः इति नोच्यते। गमनानुकूलः व्यापारः, स एव भावयति। रथः यथा गच्छेत् तथा करोति, तावदेव। सः यत्नः वा अन्यः वा नैव चिन्त्यते। गमनानुकूलः व्यापारः कश्चन, तस्य विवरणं भावयति इति शब्देन क्रियते। भावयति इत्यस्य अर्थः कः? रथः यथा गच्छेत् तथा किञ्चित् करोति, तादृश व्यापारः। सः व्यापारः कः? यत्नः इति नोच्यते अस्माभिः। कुतः नोच्यते? अचेतनेपि यथा समन्वयः भवेत् तथा वक्तव्यं किल। अतः कश्चन व्यापारः इति स्वीक्रियते, तावदेव। सम्यक् अयम् अभिप्रायः गृहीतः वा? गृहीतः। परन्तु ஒரு சம்சயம், ரதோ கச்சதி அப்படிங்கிற இடத்துல வந்து தானா வியாபாரம் ரதத்துல ஏற்படல, ஒரு புருஷனிஷ்டமா தான் ஏற்பட்டிருக்கு அப்படிங்கிறது இந்த இடத்துல வச்சு. तदस्ति परन्तु तत्र गमनानुकूलः व्यापारः रथे एव किल अस्ति। पुरुषः प्रयोजकः भवेत्। प्रयत्नं पुरुषत्वं। तदेव अहं वदामि। पश्यन्तु,
आचार्य प्रेरितः अहं किञ्चित् कार्यं करोमि, अधुना अहं करोमि इति उच्यते वा आचार्यः करोति इति उच्यते वा? आचार्य उक्तप्रकारेण अहं करोमि इत्येव किल वक्तव्यम्। यद्यपि प्रेरकः स एव, अथापि कार्यं तु अहमेव करोमि। तद्वत् रथगमनं प्रति सारथेः एव प्रयोजकत्वं वर्तते, परन्तु रथो गच्छति इत्येव किल व्यवहारः। अन्यथा किं भवति, रथो गच्छति इति व्यवहारः एव न स्यात् लोके। सारथी रथं गमयति इत्येव व्यवहारः भवेत्, रथो गच्छति इति व्यवहारः नैव स्यात्। अतः कश्चन व्यापारः अस्ति, सः व्यापारः कः इति नोच्यते। सः व्यापारः पश्यन्तु, रामः पठति, अत्र पठनानुकूला कृतिः आत्मनिष्ठव्यापारः, आत्मनिष्ठः यत्नः एव व्यापारशब्देन उच्यते। सम्यक् अस्ति वा? रामः पठति, अत्र पठनानुकूला कृतिः एव आत्मनिष्ठव्यापारः एव। आत्मनिष्ठव्यापारः इत्यपि मास्तु, क्लेशः भवेत्। पठनानुकूला कृतिः एव व्यापारशब्देन उच्यते। सम्यक् अस्ति वा? अस्ति। तद्वत् रथो गच्छति इत्यत्र गमनानुकूला कृतिः इति वक्तुं न शक्यते, रथे कृतिर्न भवति। अन्यः कश्चन कोऽपि पदार्थः तत्र भवति इति चिन्तयतु, तस्य व्यापारशब्देन व्यवहारः। सम्यक् अस्ति वा? तर्हि पठति इत्यत्रापि पठनानुकूलस्य व्यापारशब्देन व्यवहारः, रथो गच्छति इत्यत्रापि गमनानुकूलस्य व्यापारशब्देन व्यवहारः। उभयत्र पदार्थः भिन्नः। पठति इत्यत्र पठनानुकूलः पठनजनकः पदार्थः अन्यः, रथो गच्छति इत्यत्र गमनानुकूलः पदार्थः जनकः पदार्थः अन्यः, परन्तु उभयत्रापि व्यापारशब्देनैव सः पदार्थः निरूप्यते। सम्यक् अस्ति वा? सम्यक् गृहीतं किल अधुना? अत एव आख्यातार्थः प्रयत्नः इति सर्वत्र वक्तुं न शक्यते इति एतेषाम् अभिप्रायः। तदपेक्षया एवं वक्तुं शक्यते किल, किमिति, धात्वर्थ अनुकूलः व्यापारः इति सामान्यतया निर्देशः कर्तुं शक्यते न वा? शक्यते, कर्तुं शक्यते। अत एव ग्रन्थकारः एवं वदति, प्रयत्नः भावना इति चेत् न रथो गच्छति इत्यत्र तदभावप्रसङ्गात् भवतु। रथो गच्छति इत्यत्र कृतिः मास्तु, स्पन्दः इति स्वीकुर्मः। रामः पाठं पठति इत्यत्र पठनानुकूलः व्यापारः कृतिः, तत्र क्लेशो नास्ति। अतः रथो गच्छति इत्यत्र किं कुर्मः, गमनानुकूलः व्यापारः कः इत्युक्ते तत्र स्पन्दः। तर्हि किं जातम्, अनुकूलव्यापारः चेतनपदार्थः चेत् कृतिः, अनुकूलव्यापारः अचेतनपदार्थे वक्तव्यः चेत् तत्र स्पन्दः। एवमस्तु, सम्यक् गृहीतं वा? उभयोः अपि व्यवहारः कथं, व्यापार अनुकूलव्यापारशब्देनैव व्यवहारः। अहम् एकं किञ्चित् उदाहरणं वदामि, लौकिक उदाहरणं। ह्यः किञ्चित् मैच प्रवृत्तम् अस्ति इति चिन्तयतु। इंग्लैंड टीम मध्ये तस्मिन् गणे कश्चन नायकः भवति। अस्माकं देशस्य नायकः कश्चन वर्तते। तस्य इंग्लैंड देशस्य नायकस्य नाम किम् अस्ति, रूट इति अस्ति। अस्माकं देशस्य नायकः यः अस्ति तस्य शुभमन् गिल इति वर्तते। पश्यन्तु, देशनायकस्य नाम अत्र भिन्नं तत्र भिन्नं, परन्तु उभयोः संग्रहार्थं मया एकः शब्दः प्रयुज्यते, नायकः इति। गणनायकः इति शब्दः प्रयुज्यते। गणनायकः इंडिया देशस्य
भारतदेशस्य गणनायकः इति शब्दः यदा उच्यते तदानीं तस्य अर्थः कः? कः? कैप्टन शुभमन् गिल इत्यर्थः। गणनायक शब्दः एव मया व्यवहृतः, परन्तु तस्य अर्थः अन्यः। यदा इंग्लैंड देशस्य नायकः गणनायकः इति उच्यते तदानीं तस्य अर्थः अन्यः। यत्र यः योग्यः सः गृह्यते, परन्तु शब्दस्तु समानः, गणनायकः गणनायकः इति। तद्वत् प्रकृतस्थले पश्यन्तु, रामः पठति इति उक्तम्। अत्र चेतन पदार्थः वर्तते इति कृत्वा पठनानुकूलः कः अस्ति इति पृच्छामश्चेत् किम् उत्तरं भवति? कृतिः। सम्यक्, कृतिः, व्यापारः, आत्मनिष्ठव्यापारः। रथो गच्छति इत्यत्र स्पन्दः। स्पन्दः एवमस्तु, परन्तु पदार्थद्वयम् उच्यते भवता। आख्यातार्थः तत्र अन्यः अत्र अन्यः, अन्यः अस्तु, परन्तु तस्य बोधनार्थं मया एकः एव शब्दः प्रयुज्यते। किमिति? गणनायकः। गणनायकत्वेन उभयोः संग्रहः मया कृतः। यथा तत्र तद्वत् अत्र अनुकूलव्यापारत्वेन संग्रहः क्रियते। अनुकूल धात्वर्थानुकूलत्वेन उभयोः संग्रहः क्रियते। उभयोः इत्युक्ते कस्य? प्रयत्नस्य, स्पन्दस्य च। सम्यक् इदम् अवगतं वा? अवगतम्। तदेव अत्र उच्यते। पश्यन्तु, रथो गच्छति इत्यत्र क्लेशः, प्रयत्नः नास्ति इति कृत्वा क्लेशः। स्पन्दः इति चेत् तत् क्वचित् नास्ति। एतावता संग्रहः न कृतः, प्रयत्नः अर्थः इति स्वीकुर्मः इति उक्तं, क्वचित् क्लेशः। तर्हि रथो गच्छति इत्यत्र क्लेशः प्रदर्शितः। तादृशस्थले दोषवारणार्थं स्पन्दः इत्यर्थः गृहीतः। स्पन्दार्थं चेतनत्वम् नापेक्षितम्। स्पन्दः इत्युक्ते बुद्धिपूर्वकं तत्र चलनं न क्रियते इत्यर्थः। अस्माभिः उदाहरणमपि उच्यते। शीतज्वरः अस्ति चेत् तत्र शरीरस्य उपरि पातनं भवति। तदानीं वयं तं पृच्छामः चेत् किमर्थम् एवं करोषि, एवम् उपरि गच्छसि इति पृच्छामश्चेत् सः किं वदेत्? अहं न गच्छामि, बुद्धिपूर्वकं किमपि न करोमि, मदीयं शरीरं तथा स्वयं गच्छति। अर्थात् यत्नं विनापि स्पन्दते, चेष्टते इति सः वदेत्। तर्हि स्पन्दार्थं किं नापेक्षितं? तत्र बुद्धिपूर्वकः यत्नः नापेक्षितः। अत एव रथो गच्छति इत्यत्र स्पन्दः अस्तु इत्युक्तम्। पश्यन्तु, पठति इत्यत्र तु आख्यातार्थः कृतिः इति उच्यते चेत् क्लेशो नास्ति, परन्तु रथो गच्छति इत्यत्र क्लेशः। तत्र क्लेशवारणार्थं स्पन्दः एव आख्यातार्थः अस्तु इत्युक्तम्। परन्तु स्पन्दः उक्तः चेदपि अन्यत्र क्वचित् क्लेशः। कुत्र क्लेशः इत्युक्ते मानसत्यागरूपे यजतौ अव्याप्तेः। यजति इत्यत्र आख्यातार्थः न स्पन्दः, किन्तु मानसत्यागः। तत्र स्पन्दः एव नास्ति, शरीरचेष्टा एव नास्ति, शरीरसम्बन्धः एव नास्ति, मानसिकत्यागः। मनसा कश्चन पदार्थः त्यज्यते, तर्हि तत्र मानसिकव्यापारः एव अस्ति, न शरीरव्यापारः न वा स्पन्दः। शरीरव्यापारः नास्ति इत्युक्ते स्पन्दः नास्ति इत्येव। तर्हि तादृशस्थले अव्याप्तिः भवति। अतः पश्यन्तु, आख्यातार्थः यत्नः इति स्वीक्रियते चेत् कुत्र दोषः भवेत्? रथो गच्छति इत्यत्र अचेतने। अचेतने, सम्यक्, अचेतने। रथो गच्छति इत्यत्र दोषवारणाय अस्माभिः स्पन्दः आख्यातार्थः इत्युक्तं चेत् को अव्याप्तिः? यजति मानसत्यागरूप व्यापारे अव्याप्तिः। अतः किं क्रियते? उभयसाधारणम् उदासीनत्व विच्छेद सामान्यं भावना। उभयसाधारणं नाम चेतनाचेतन साधारणं, साधारणं विच्छेद। विच्छेदो नाम भेदः।
पश्यन्तु मानसिकत्यागः यत्र क्रियते तत्रापि कश्चन भेदः द्रव्यभेदः मदीयत्वं तत्र नष्टम् अन्यदीयत्वम् उत्पन्नम् एवमेव रथो गच्छति इत्यत्रापि भेदः अस्ति एव देशात् देशं गच्छति तथा च सर्वत्र कश्चन विच्छेदः भवत्येव अतः स एव आख्यातार्थः इत्यस्तु इति कश्चन अतिरिक्तः पक्षः आरब्धः उभय साधारणम् उदासीनत्व विच्छेद सामान्यं भावना इति चेत् एतावत्पर्यन्तं केचन पक्षाः अयुक्ताः पक्षाः निरूपिताः तस्य खण्डनं क्रियते न इति किमर्थम् एते पक्षाः अयुक्ताः इत्युक्ते पश्यन्तु अत्र पूर्वं ततो भवितुः ओदनस्य प्रयोजकव्यापारत्वात् निजन्तेन भावनाशब्देन उच्यते इति आरभ्य भावयति इति शब्दप्रतिपाद्यत्वं कयोः उक्तं केवलम् आर्थिभावनायाः वा केवलं शाब्दिभावनायाः वा अथवा उभयोः अपि वा उभयोः अपि तर्हि उभय सामान्यं किञ्चित् निरूपणीयम् यः अर्थः आख्यातार्थः इति निरूप्यते सः उभय सामान्यं भवेत् इति ग्रन्थकर्तुः अभिप्रायः अतः प्रयत्नः इति यदुक्तम् अथवा विच्छेदः इति यदुक्तं स्पन्दः एतत् सर्वम् आर्थिभावनायाः विषये एव सङ्गच्छते आख्यातार्थ विषये एव सङ्गच्छते न तु शाब्दीभावनायाः विषये कुतः शाब्दीभावना इत्युक्तं किल सा का अस्ति लोके आचार्यादि प्रेरक पुरुषनिष्ठः अभिप्राय विशेषः इच्छा विशेषः वेदे तु शब्दनिष्ठः धर्मः इत्युक्तं शब्दनिष्ठः धर्मः प्रयत्नः वा भेदः वा स्पन्दः वा कोऽपि भवितुं नार्हति कुतः शब्दः विभुपदार्थः मीमांसा शास्त्रानुसारेण शब्दः विभुपदार्थः वर्तते तर्हि तत्र कथं वा स्पन्दः भवितुमर्हति नैव भवितुमर्हति तर्हि निरुक्ताः ये पदार्थाः तेषु कोऽपि पदार्थः शब्दे भवितुं नार्हति शब्दस्य विभुत्वात् अतः तस्यापि यथा संग्रहः भवेत् शाब्दिभावनायाः अपि तथा अत्र निरूपयितुं न शक्यते भावयति शब्देन तु उभयोः अपि संग्रहः कर्तुं शक्यते अतः स एव समञ्जसः पक्षः वर्तते इति ग्रन्थकर्तॄणाम् अभिप्रायः पश्यन्तु न इति खण्डितं शब्दभावनायाम् अव्याप्तिः अव्याप्तिः इत्युक्तत्वादेव किम् अवगम्यते उभय सामान्यं किञ्चित् वक्तव्यम् इति ग्रन्थकर्तुः अभिप्रायः इति अवगम्यते यस्मात् ग्रन्थकर्त्रा किमुक्तम् अव्याप्तिः इत्युक्तं तस्मात् उभय सामान्यं किञ्चित् निरूपणीयम् आर्थी भावना शाब्दी भावना इत्युभय सामान्यं निरूपण कश्चन पदार्थः अस्ति इति निरूपणीयम् इति ज्ञायते न हि कुतः स्पन्दः वा अन्यः वा निरुक्तः शब्दे नास्ति इत्युच्यते तस्य कारणं निरूप्यते न हि शब्दस्य विभोः अचेतनस्य स्पन्दः प्रयत्नः वा अस्ति लिंग लेट लोट तव्य प्रत्यय मात्र गता शब्द भावना इत्युक्ते अन्यत्र कुत्रापि वर्तते इति न केवलं शब्दे एव भवति इत्यर्थः शब्दगतः अतः तादृश शब्दे प्रयत्नः वा स्पन्दः वा भेदः वा न भवितुमर्हति सम्यक् अर्थः गृहीतः किल आमन्न अत्र आख्या यत्नः अस्माभिस्तु यत्नः इत्येव गृह्यते किल बहुकालात् ग्रन्थे तथैव पठित्वा अस्माकं संस्कारः वर्तते अतः यत्नः इत्येव स्वीक्रियते कुतः तथा अधुनैव खण्डितं पुनः तत् स्वीक्रियते चेत् नवीन मीमांसकैः कथं निरूपितम् इत्युक्ते रथो गच्छति इत्यादिषु लक्षणया आश्रयत्वम् अर्थः इति यत्नः न अर्थः यत्र यत्र यत्नः अर्थः तत्र आख्यातार्थः यत्नः एव भवति शक्यार्थः यत्र न सामञ्जस्यं न भवति अन्वयः न भवति तादृशस्थले आख्यातप्रत्ययेन यत्नः नोच्यते
अन्यः अर्थः लक्षणया स्वीक्रियते इति निरूपितम्। अत एव अस्माभिः इतः पूर्वं ये ग्रन्थाः पठिताः तत्र सर्वत्र किं निरूपितम्? आख्यातार्थः यत्नः इत्येव निरूपितम्। अत्र तु प्राचीनभाषा वर्तते, प्राचीन शाब्दीभावनायां यत्नः कथं न भवति न भवति। एतैः उभयसामान्यं किञ्चित् निरूपणीयम् इति यत्नः कृतः। यथा वा अर्थसङ्ग्रहे येन केनापि उभयं द्वयमपि एकमिति न गृह्यते प्राचीनैः अपि। अत्र मया इदं किमर्थम् आरब्धं? प्रयत्नः इति प्रयत्नः आख्यातार्थः इति चेत् रथो गच्छति इत्यत्र अव्याप्तिः, अतः प्रयत्नः न आख्यातार्थः इत्युक्तं किल? श्रूयते वा? एतैः ग्रन्थकारैः उक्तं किल प्रयत्नः न आख्यातार्थः इति। वस्तुगत्या आख्यातार्थनिरूपणार्थम् एतैः न प्रवृत्तम्, उभयसामान्यं किञ्चित् निरूपयितुम्। एतेषामपि अभिप्रायः आर्थीभावना इत्युक्ते प्रयत्नः इत्येव। एतैः किमर्थम् अयं प्रयासः कृतः इत्युक्ते उभयसामान्यं किञ्चित् निरूपणीयमिति, तावदेव। अतः प्रयत्नः न आख्यातार्थः इत्यादिकम् आरब्धम्। सम्यक् गृहीतं वा? सर्वेषामपि मीमांसकानां मते, प्राचीन नवीन मते प्रयत्नः एव आख्यातार्थः, अर्थात् आर्थीभावना एव। ஆக்கியாதாம்சத்துல சாப்தி பாவனானது வராது அப்படிங்கிறது தானே அர்த்தாத் सः अन्यः एव। शाब्दी भावना तु लिङ्गर्थः किल? एतैः सङ्ग्रहार्थं कश्चन यत्नः कृतः। புரிஞ்சிடுத்து இருந்தாலும் ஒரு தடவை கேட்கணும், இந்த குழப்பம் வந்து अतएव पश्यन्तु, एतैः अपि अग्रे किं लिख्यते? लिङ् लेट् लोड् तव्य प्रत्यय मात्र गता शब्दभावना। तर्हि शब्दभावना अन्यैः शब्दैः उच्यते, आर्थीभावना तु सर्व आख्यातगत अर्थभावना इत्युच्यते, आख्याते शब्देन उच्यते। अधुना शाब्दी भावना लिङ् लोट् तव्य प्रत्ययैः निरूप्यते इत्युक्तं किल? तदर्थम् एकः श्लोकः प्रदर्श्यते। अभिधा शब्दगता एषा भावना शाब्दी भावना इति निरूपयितुं श्लोकः उच्यते। अभिधा भावनामाहुः अन्यामेव लिङ्गादयः। पश्यन्तु, लिङ्गादयः शाब्दी भावनामाहुः। तर्हि शाब्दी भावना वाचक शब्दाः एते वर्तन्ते, वाचकाः शब्दाः एते वर्तन्ते। आर्थी भावनायाः वाचकः शब्दः आख्यात शब्दः। अर्थात्मभावनात्वन्या सर्वाख्यातेषु गम्यते इति तत्र वार्तिकश्लोकः। अत्र स्थापयामः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।